समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वारा येषां सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः
धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना। ॐ ते समत्ता जनपदेषु धनानि तेषां यशंसिन च सदति धर्मवर्गः धन्यास्त एव निभृतात्मज वृत्त्यद्वरा जेषं सदाभ्यदयदा भवता प्रसन्ना।